मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्रं च आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे चक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोवंशि च मे शरीराणि च मे चैष्टं च आधिपत्यं च मे मन्युश्च मे वामश्च मे मनश्च मे भश्च मे क्षेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वष्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे श्रवणं च मे निद्रा च मे धर्ता च मे क्षेमश्च मे श्रुतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे शीलं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्तं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्च मे सोऽनृता च मे भयश्च मे रसश्च मे पृदं च मे मधु च मे सद्गिश्च मे सपीतिश्च मे कृष्यश्च मे वृष्टिश्च मे चैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे भूयवाश्च मे नं च मे श्रुश्च मे व्रीहयश्च मे गवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे हल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नभश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च मे विरुधश्च महोषधयश्च मे कृष्णपत्यं च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च मयीन्द्रश्च मे सोमश्च मयीन्द्रश्च मे सविता च मयीन्द्रश्च मे सरस्वती च मयीन्द्रश्च मे पूषा च मयीन्द्रश्च मे बृहस्पतिश्च मयीन्द्रश्च मे मित्रश्च मयीन्द्रश्च मे वरुणश्च मयीन्द्रश्च मे त्वष्टा च मयीन्द्रश्च मे धाता च मयीन्द्रश्च मे विष्णुश्च मयीन्द्रश्च मे शिवश्च मे मरुतश्च मयीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मयीन्द्रश्च मेऽन्तरिक्षं च मयीन्द्रश्च मे द्यौश्च मयीन्द्रश्च मे दिशश्च मयीन्द्रश्च मे मूर्धा च मयीन्द्रश्च मे प्रजापतिश्च मयीन्द्रश्च मे अगुंशश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च मौपागंशश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च म
ग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरतु ग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे आर्योजनश्च मे इद्मश्च मे भव्यश्च मे वेदिश्च मे दिष्टियाश्च मे श्रुतश्च मे त्रमसाश्च मे ग्रावाणश्च मे स्वरमश्च मौपरभाश्च मे दिशमणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च महादवनीयश्च म आग्नेन्द्रं च मे हविर्दानं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे बभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे जौश्च मे चक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पताम् ऋक्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतश्च मे व्रतं च मे होरात्रयो वृष्ट्या बृहद्रदन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दित्यवाक्च मे दित्यौही च मे पञ्चाभिश्च मे पञ्चाभी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्च मे तुर्यौही च मम ष्टमाच्च मे पष्टौही च मे शाच मे वृषभश्च मे धेनुश्च मे नर्भाञ्च मे धेनुश्च महायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् मदानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे ष्ठौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षष्ठाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे ष्ठाचत्वारिंशच्च मे वाजश्च प्रसवश्च पिजश्च क्रतुश्च सुवश्च मूर्धा च यज्ञगच्चान्त्यश्च चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च ॐ विरादे महमोर्मनुर्यज्ञनीर्बृहस्पतिरुत्तामतानि जगं सद्विश्वे देवासोक्तवाच पृथिवीमाधर्मामाहिगंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्याम् मनुष्येभ्यस्तं वा देव अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः